नमस्कारः श्रोतारः। साम्प्रतं संस्कृत साप्ताहिकी कार्यक्रमस्य प्रसारणं श्रोष्यन्ति भवन्तः, यत्र वयं संस्कृत जगतः विविध ज्ञान सम्पृक्तान् घटनाक्रमान् प्रस्तोष्यामः। अहमस्मि लता, कार्यक्रमस्य उद्घोषिका। सर्वादौ तावत् सुभाषितेनैव कार्यक्रमस्य आरम्भं कुर्मः। शृणुमस्तावत् किं नवम् उपदिशति अद्यतनं सुभाषितम्। सुभाषितं गायति नरेन्द्र दत्त सेमवालः। सत्यं धर्मस्तपो योगः, सत्यं धर्मः सनातनः, सत्यं यज्ञः परः प्रोक्तः, सर्वं सत्ये प्रतिष्ठितम्। सत्य ही धर्म, तप और योग है। सत्य ही सनातन ब्रह्म है। सत्य को ही परम यज्ञ कहा गया है तथा सब कुछ सत्य पर ही टिका हुआ है। मित्राणि, प्रसंगः इति अस्ति अग्रिमः अनुभागः। चलामस्तावत् दिव्यानंद झाः प्रति। यो हि इदानीं सुमधुर ध्वनिना प्रस्तौति शिव स्तुति परकं प्रसंगम्। विश्वोद्भव स्थिति विनाशन कारणाय सत्यात्मने भुवन सागर तारकाय कल्याण कर्म निरताय सुरेश्वराय नित्यं नमः स्मर हराय शिवान्विताय अज्ञान सागर समुद्धरणोद्यताय कर्म प्रियाय निज धर्म परायणाय योगीश्वराय सकलेप्सित साधकाय नित्यं नमः स्मर हराय शिवान्विताय। सम्मान्याः श्रोतारः, संस्कृत साहित्येषु उपदिष्टस्य श्रवणानन्तरम् अधुना अग्रेसरामः, यत्र आसप्ताहं प्रसार्यमाणाः वार्ताः प्रस्तूयन्ते। साप्ताहिक्यः वार्ताः प्रस्तौति डॉक्टर सुषमा कुमारी। राष्ट्रपतिना श्रीमत्या द्रौपदी मुर्मू वर्यया युव लोकसेवकान् प्रति समाह्वानं कृतं यत् ते पूर्ण समर्पणं सहैव कार्याचरणम् आचरेयुः। प्रधानमन्त्री नरेन्द्र मोदी स्मार्ट हैकथॉन इति समित्यां प्रतिपादितवान् यत् युवजनानाम् अभिनव विचाराः एव आगामिषु 25 वर्षेषु भारतदेशं शीर्षे स्थाने स्थापयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी 2 दिवसात्मकीय गुजरात राज्यस्य यात्रायां वर्तते। श्रीमोदी अत्र विविध विकास परियोजनानां शुभारम्भोऽपि विधास्यति। केन्द्र प्रशासनेन गोधूम चूर्णस्य निर्याते प्रतिबन्धः स्थापितः। गृहमन्त्रिणा अमित शाहेन सुरक्षाबलानि जम्मूकश्मीरे आतंकरोधि अभियानं प्रवर्तनाय निर्दिष्टानि। वीवीएस लक्ष्मणः एशिया चषक क्रिकेट स्पर्धा श्रृंखलायाम् अन्तिम प्रशिक्षकः नियुक्तोऽस्ति। सम्मान्याः श्रोतृवृन्दाः, साप्ताहिक्यः वार्ताभ्यः पश्चात् वयं ज्ञान विज्ञान निदर्शनं प्रभागं प्रस्तौमः। अस्मिन् क्रमे अद्य अस्माभिः सार्धम् अतिथित्वेन संवादार्थं समुपस्थितः अस्ति श्रीलाल बहादुर शास्त्री केन्द्रीय विश्वविद्यालयस्य वरिष्ठाचार्यः प्रोफेसर जवाहरलाल शर्मा वर्यः। भवता सह संवादं करोति युवराज भट्टराई। अद्य अस्माभिः साकं संवादार्थम् उपस्थितोऽस्ति भारतीय प्राच्य शास्त्रज्ञान परम्परा संवाहकः, विविध विषय विज्ञः, दर्शनाचार्यः, वेदांत शास्त्र तत्वपारावारिणः, महामनीषी श्री लाल बहादुर शास्त्री केन्द्रीय विश्वविद्यालयस्य दर्शन विभागस्य वरिष्ठः आचार्यः प्रोफेसर जवाहरलाल शर्मवर्य। आचार्य शर्मवर्य, भवते स्वागतम् आकाशवाण्याः संस्कृत साप्ताहिकी कार्यक्रमे। सर्वेभ्यः नमो नमः। अत्रागत्य अहं नितराम् आनन्दितोऽस्मि
भवतः सत्कारेण भवतेऽपि भूयांसि धन्यवादाः। मान्य महोदय, सर्वादौ अहं प्रष्टुमिच्छामि यत् भवान् तु संस्कृतस्य आचार्यः, विश्वविद्यालये प्रौढछात्रान् संस्कृतं पाठयति। अहं जिज्ञासे यत् तत्र विश्वविद्यालयीय छात्रेषु संस्कृताध्ययनं प्रति कियत् आकर्षणं दृश्यते, कीदृशः अस्ति तेषां दृष्टिकोणः संस्कृतं प्रति, कृपया संक्षिप्य प्रतिपादयतु। अत्र शोभनः प्रश्न उत्थापितः भवता। वस्तुतः छात्राणां संस्कृतस्य अध्ययनं प्रति यत् चिन्तनं दृश्यते तत्तु निश्चयेन चिन्ताजनकं वर्तते, अत्यन्तमेव संकुचितं चिन्तनं वर्तते। प्रथमतः संख्यादृष्ट्या छात्राः संस्कृतस्य अध्ययने न्यूनाः प्रवृत्ताः भवन्ति। तत्र किं कारणम् इत्यत्र इदमेव वक्तुं शक्यते यत् ये संस्कृतसेविनः सन्ति ते संस्कृतस्य अध्ययनस्य यद् वैशिष्ट्यं वर्तते, संस्कृते निहितं यद् विज्ञानं वर्तते, तेषां यादृशं प्रदर्शनं करणीयम् आसीत् तादृशं प्रदर्शनं नैव कुर्वन्ति। संस्कृत साहित्यं वा सर्वेषां ज्ञान विज्ञानानां मूलम् इत्यत्र नास्ति सन्देहः। तथापि यावत् संस्कृते निहितानां तत्त्वानां ज्ञान विज्ञानानां सामान्यजनेषु प्रकाशनं न भवति तावत् संस्कृते सामान्यजनानां प्रवृत्तिः नैव भवितुमर्हति। सामान्यजनेषु यावत् अपेक्षितं प्रकाशनं तावत् अवश्यमेव कर्तव्यम्। अतएव लौकिकानां जनानां संस्कृतं प्रति प्रवृत्तिः सम्प्रति न दृश्यते। संस्कृते नाट्यविद्या, अध्यात्मविद्या, अंतरिक्ष विद्या किं नास्ति संस्कृते, परन्तु एताः विद्या एते ज्ञानं सर्वं सामान्यजनानां कृते अज्ञातमेव वर्तते। द्वितीयः पक्षः अपि वर्तते भाषादृष्ट्या। यद्यपि अन्यया भाषया अपेक्षया संस्कृतभाषायाः अभ्यासः सुकरः भवति, तथापि जनेषु भ्रान्तिरस्ति। कीदृशी भ्रान्ति यदस्ति, संस्कृतं कठिना भाषा, संस्कृतं ब्राह्मणानां भाषा, संस्कृतं कर्मकाण्डस्य भाषा, संस्कृतं विशिष्टजनानां भाषा। एतादृशाः भ्रान्तयः सामान्यजनान् संस्कृतात् दूरीं करोति। अतः एतादृशां भ्रान्तीनाम् अपसरणम् आवश्यकम्। तद्दायित्वम् अस्मादृशानामेव वर्तते। वस्तुतः संस्कृतं सर्वेषां भाषा वर्तते। संस्कृते निहितं विषयाः सर्वेषां कृते वर्तते। सर्वे संस्कृतं पठितुं शक्यन्ते। आचार्यवर, सम्प्रति भारतवर्षे संस्कृताध्ययनस्य या परिपाटी अथवा संस्कृताध्यापन व्यवस्था प्रचलति, किं तया परिपाट्या व्यवस्थया च भारते संस्कृतं पुनरुज्जीवितं भवितुं शक्नोति अथवा तत्र परिष्कारस्य आवश्यकता वर्तते? अस्मिन् विषये आचार्यत्वेन भवतः किमस्ति अभिमतं? कृपया प्रतिपाद्यताम्। भवद्भिः सत्यमुक्तम्। वस्तुतः संस्कृतस्य उत्थानं पुनर्जीवनं तावत् नैव भवितुं शक्नोति यावत् सामान्यजनानां संस्कृतं प्रति प्रवृत्तिः न स्यात्। पुराकाले सर्वे जनाः संस्कृतं वदन्ति स्म, व्यवहरन्ति स्म। तस्य प्रमाणमपि अस्ति। राजा भोजः एकदा कश्चित् क्षीणकायं पुरुषं शिरसि काष्ठं नीत्वा गच्छन् पुरुषं दृष्ट्वा पृष्टवान्, किं ते भारं न बाधति? भोजस्य इदं वचनं श्रुत्वा क्षीणकायः पुरुषः उक्तवान्, भारं न बाधते राजन्, यथा बाधति बाधते। तात्पर्यं किं? पुराकाले कश्चित् लकलहारापि संस्कृते दक्षः आसीत्। अन्यदपि तत्र प्रमाणं वर्तते। राजा भोजस्य इदम् उद्घोषणा अस्ति, विप्रोऽपि यो भवेत् मूर्खः स पुराद् बहिरस्तु मे, कुम्भकारोऽपि यो विद्वान् स तिष्ठतु पुरे मम। अपि च कश्चित् वस्त्रकारः वदति राज्ञः भोजस्य सभायां, कवयामि वयामि यामि राजन् इत्यादीन् दृष्ट्वा अनुमातुं शक्यते यत् पुराकाले संस्कृतं कण्ठे कण्ठे आसीदिति। अतः संस्कृतस्य पुनर्जीवनाय अध्ययन अध्यापनस्य सम्प्रति या व्यवस्था वर्तते, तस्यां व्यवस्थायां
आवश्यकं संशोधनम् अपेक्षितं वर्तते। पाठ्यक्रमाः आकर्षकः, अध्यापनस्य पद्धतिरपि अत्यन्त आकर्षकः स्यात् इत्यादिभिः उपायैः निश्चयेन संस्कृतस्य उत्कर्षः भविष्यति इति अस्ति मे मतिः। प्रोफेसर शर्मा महोदय, एतत्तु सर्वविदितमेव यत् संस्कृतभाषायां मानवानां पूर्णविकासाय आवश्यकाः सर्वे भावात्मकाः, आध्यात्मिकाः, धार्मिकाः, तार्किकाः, वैज्ञानिकाः च पक्षाः निहिताः सन्ति। परं भाषामिमाम् अविज्ञाय एतेषां विषयाणां हृदये प्रवेशः सुदुष्करः भवति। अतः एतत् सर्वं सम्पादनार्थं सरलरीत्या रुचिकरोपायेन च संस्कृतभाषायाः अध्यापनेन भाषाशिक्षणं कथंकारं कर्तुं शक्यते तद्विषये भवतः किमस्ति मन्तव्यम्? कृपया श्रोतृजनेभ्यः प्रतिपाद्यताम्। अयमस्ति प्रासंगिकः प्रश्नः। वस्तुतः यद्यपि इदं सत्यं कस्यचिदपि विषयस्य ज्ञानाय भाषायाः अभ्यासः आवश्यकः, परन्तु यदस्माकं मातृभाषा वर्तते तया एव भाषया संस्कृत साहित्यस्य अनुदित ग्रन्थानाम् अध्ययनेन संस्कृते निहितानां विषयाणां प्रारम्भिकं ज्ञानं तु वयं कर्तुं शक्यते। विषयस्य प्रारम्भिके ज्ञाने जाते स्वस्वरुच्यानुसारं भाषायाः अभ्यासेन तात्विक ज्ञानाय अपि प्रवृत्तिः कर्तुं शक्यते। तात्विक ज्ञानाय भाषायाः अभ्यासः आवश्यकः। सच अभ्यासः कथं स्यात् तत्कृते यथा मया पूर्वम् उक्तं लघु लघु पाठ्यक्रमेण भाषा शिक्षण पाठ्यक्रमद्वारा भाषायाः अभ्यासः कर्तुं शक्यते। तस्य पाठ्यक्रमस्य संरचना रोचकः आकर्षकः स्यात्। नाटकेन भाषा शिक्षणं, क्रीडया भाषा शिक्षणं, संगीतमाध्यमेन भाषायाः ज्ञानं कर्तुं शक्यते। इत्थं विषयस्य ज्ञानमपि भविष्यति, भाषायाः ज्ञानमपि भवितुमर्हति। तत्कृते छात्रेषु रुच्युत्पादनम् आवश्यकम्। एतदस्ति मुख्यः। मान्यवर, आधुनिके परिवेशे शिक्षा जगति नैके नूतनाः विषयाः उदीयमानाः उदिताः च सन्ति, यत्र युववर्गस्य आकर्षणम् अधिकं दृश्यते। तर्हि युवजनाः किमर्थं तान् आधुनिकान् विषयान् त्यक्त्वा संस्कृतं पठेयुः इति विषये अध्यापकत्वेन किमस्ति भवतः मन्तव्यं, किञ्च समाधानम्? बहु साधु पृष्टम्। अयमस्ति साधु प्रश्नः। अयि भो शृणोतु। आधुनिके परिवेशे ये नूतन विषयाः सन्ति तेषु युवावर्गस्य या प्रवृत्तिः दृश्यते सा प्रवृत्तिः किमर्थं भवति? तत्र युवानः आधुनिके विषये या प्रवृत्तिः वर्तते तत्र अर्थलाभः, धनार्जनः कारणम्। अर्थलाभस्य अवसरः, धनार्जनस्य अधिकः अवसरः एव तत्र कारणं वर्तते। मान्य महोदय, भवतः संवादार्थं नैजः समयः कल्पितः, तदर्थं भवते भूरि भूरि धन्यवादाः। नमो नमः। भवद्भिः एतादृशः समयः कल्पितः, मह्यम् अवसरः प्रदत्तः, एतदर्थं भवतीनां च सर्वेषां कृते धन्यवादं वितीर्य सर्वेभ्यः नमस्करोमि। धन्यवादाः, नमस्काराः। भवते समग्र साप्ताहिकी समूहाय च साप्ताहिकी श्रोतारः नित्यं सर्वेभ्यः नमो नमः, सर्वेभ्यः धन्यवादाः। माननीयाः श्रोतारः, संस्कृतभाषायाः समुपासकाः किं विशिष्टं व्यवहरन्ति इति ज्ञातुं चलामः सुषमा कुमारीं प्रति, या हि संस्कृत दिग्दर्शने अस्मिन् चरणे संस्कृत जगतः विशिष्टाः वार्ताः संकलय्य प्रस्तौति। कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालये अन्ताराष्ट्रिय व्याख्यानमाला भारतीय विद्या एवं शोध इति विषये सम्पादितास्ति। अत्र अध्यक्षत्वेन ऑस्ट्रेलिया देशे केनबरा प्रान्ते लेखिका श्रीमती मित्रा देसाई इति विराजितास्ति। साहित्य अकादम्याः प्रवर्तमान वर्षाय साहित्य अकादमी बाल साहित्य पुरस्कार अन्तर्गतं
एकं सचित्रं प्रहेलिका शतकम् अभिनव संस्कृत प्रहेलिकाः इति पुस्तकं प्रकाशितम्। पुस्तकस्य लेखकः डॉक्टर कुलदेव शर्मा वर्तते। वाराणसी स्थिते सम्पूर्णानन्द संस्कृत विश्वविद्यालये प्रवर्तमान वर्षाय शोध प्रवेश परीक्षायाः परिणामो घोषितः। शोध प्रवेश परीक्षायां न्यूनतम शतांक इतोधिकाश्च अंक प्राप्ताः अभ्यर्थिनः एव उत्तीर्णाः जाताः। मित्राणि, साम्प्रतं समागतः बालमनोवल्लरी प्रभागस्य प्रसारणकालः। तावत् एकां शिक्षाप्रदां कथां श्रावयति डॉक्टर साधना शर्मा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति सिंहः वृषभाश्च। एकदा त्रयः वृषभाः परस्परं मित्राणि आसन्। ते एकत्र मिलित्वा वसन्तः, चरन्तः, क्रीडन्तः आसन्। तस्मिन् क्षेत्रे एव एकः सिंहः अपि आसीत्। सः सिंहः बहुवारं वृषभाणाम् उपरि आक्रमणम् अकरोत्, किन्तु ते वृषभाः अपि मिलित्वा प्रत्याक्रमणं कुर्वन्ति स्म, येन सिंहः वारं वारं पलायनं करोति स्म। इदानीं सिंहः एकम् उपायं विचार्य एताः वार्ताः क्षेत्रे प्रसारितवान् यत् तेषु वृषभेषु एकः वृषभः अस्ति यः मित्रे वञ्चयति। अनेन वृषभस्य मनसि सन्देहः प्राविशत्। इदानीं तेषु वैमत्यं जातम्। इदानीं ते मिलित्वा वसनं, चरणं, क्रीडनं न कुर्वन्तः आसन्। ते पृथक् पृथक् जाताः। केषुचित् मासेषु पृथक् पृथक् जायमानान् वृषभान् मारयित्वा सिंहः खादितवान्। वस्तुतः बालाः ते पृथक् भूत्वा एव मृताः। अतः एकतायां बलम् अस्ति। श्रोतृवृन्दाः, इदानीम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागविशिष्टं प्रति चलामः, यत्र मुदिता वेतालः भाषात्रये पञ्चवाक्यानि उपस्थापयति। प्रथमं वाक्यमस्ति अगस्त मासस्य 9 राष्ट्रीय क्रीडा दिवसः आमान्यते। पहला वाक्य है 29 अगस्त को राष्ट्रीय क्रीडा दिवस मनाया जाता है। मैथिली में 29 अगस्त के राष्ट्रीय क्रीडा दिवस मनायल जायत अछि। द्वितीयं वाक्यमस्ति पंचोत्तर 1900तमे वर्षे अगस्त मासस्य 9 मेजर ध्यानचंदः जन्म अलभत। दूसरा वाक्य है इस दिन सन 1905 में मेजर ध्यानचंद का जन्म हुआ। मैथिली में यही दिन सन 1905 में मेजर ध्यानचंद का जन्म भेलनि। तृतीयं वाक्यमस्ति मेजर ध्यानचंदः हॉकी क्रीडायाः साधक नाम्ना ज्ञायते। तीसरा वाक्य है मेजर ध्यानचंद को हॉकी का जादूगर नाम से जाना जाता है। मैथिली में मेजर ध्यानचंद के हॉकी का जादूगर कहल जायत छनि। चतुर्थं वाक्यमस्ति सद्यैव भारत प्रशासनेन राष्ट्रीय क्रीडा पुरस्कारः मेजर ध्यानचंदस्य नाम्ना परिवर्तितः। चौथा वाक्य है हाल ही में भारत सरकार ने राष्ट्रीय खेल पुरस्कार को मेजर ध्यानचंद के नाम से जोड़ा है। मैथिली में हाल ही में भारत सरकार राष्ट्रीय खेल पुरस्कार के मेजर ध्यानचंद का नाम से जोड़ी देलक। पंचमं वाक्यमस्ति मेजर ध्यानचंदः त्रिवारम् ओलंपिक क्रीडायां विजयिनः भारतीय दलस्य सदस्यः अवर्तत। पांचवा वाक्य है मेजर ध्यानचंद ओलंपिक खेलों में 3 बार विजयी रहने वाली भारतीय टीम में शामिल रहे। मैथिली में मेजर ध्यानचंद ओलंपिक खेल में 3 बेर विजयी रहल बला भारतीय टीम में शामिल रहती। धन्यवादाः। श्रोतारः, कार्यक्रमस्य विषये भवतां प्रतिक्रियाः अस्मान् सुतरां सम्प्रेरयन्ति। सततं भवन्तः भूरि सन्देशान् सम्प्रेषयन्तु इति कामयामहे वयम्। संस्कृत साप्ताहिकी विषये निज विचारान् ईमेल माध्यमेन सम्प्रेषयन्तु इति निवेद्यन्ते भवन्तः। अस्माकं ईमेल सङ्केतोऽस्ति संस्कृतसाप्ताहिकी@gmail.com।
इदानीम् अत्रैव अवसानं संघोषयामः। अग्रिमे सप्ताहे अभिनवाङ्कम् एकम् आदाय पुनरागमिष्यामः। तावत् नमो नमः।